श्री गणेशावतार स्तोत्र। आंगिरस उवाच। अनंता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लंबोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। अनंता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स। सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः सविज्ञेयः सांख्येभ्य सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रकं। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः सविज्ञेयः सांख्येभ्य सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मासन्। तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुर प्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः सविज्ञेयः सांख्येभ्य सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। एषां भजनमात्रेण। स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परां। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रकं। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परां। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं। शोकविनाशनम धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। अनंता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लंबोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रकं न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। अनंता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च। देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्य सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्य सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै। क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रकं। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः सविज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता। गणेशांसा विनायकाः एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्ति प्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। अनंता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लंबोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः। एषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणः स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति हि। मया तत्र स्वयं लीना भविष्यति सुपुत्रकं। संयोगे मौनभावश्च समाधिः प्राप्यते जनैः। आयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता। नानाशान्ति प्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं तस्य ते लिख। भजत्वं सर्वभावेन। गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः।